तत्र तं बुद्धिसंयोगं तत्र तं बुद्धिसंयोगं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं लभते पौर्वदेहिकं लभते पौर्वदेहिकं यतते च ततो भूयः यतते च ततो भूयः यतते च ततो भूयः संसिद्धौ कुरु नन्दन संसिद्धौ कुरु नन्दन संसिद्धौ कुरु नन्दन तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन यतते च ततो भूयः संसिद्धौ कुरु नन्दन यतते च ततो भूयः संसिद्धौ कुरु नन्दन तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन।